अस्माकं प्रदेशस्य नाम उत्तराखण्ड अस्ति। अयं भारतस्य उत्तर भागे अस्ति। अस्य राजधानी देहरादूनम् अस्ति। उत्तराखण्डे द्वौ मण्डल स्तः, एकः कुमाऊँमण्डलः, अपर च गढ़वालमण्डलः। अस्य त्रयोदश जनपदा सन्ति। अत्र बहूनि तीर्थस्थानानि सन्ति। अतः जनाः दर्शनार्थम् आगच्छन्ति। अस्माकं प्रदेशः सर्वत्र प्राकृतिक सुषमा विलसति। हिमालय अस्य शोभानां वर्धयति। मंदाकिनी, अलकनंदा, रामगंगा, सरयू प्रभृति नद्यः सचन्ति। अत्र वटः, पीपलः, देवदारुः, सरलवृक्षाः सन्ति। तत्र गजः, सिंहः, भल्लुकः, हरिणादयः पशूनि वसन्ति। मयूरः, कुक्कुटः, कोकिलः, सुतादाय पक्षिणः पूजन्ति। सर्वत्र पुष्पाणि विकसन्ति बहु शोभनम्। अस्माकं प्रदेश वयं स्व बहु प्रदेशं बहु इच्छामः। अस्य जयगानं गायाम। जय रे भूमि उत्तराखण्ड।